ओम श्री गुरुभ्यो नमः। हरिः ओम। चैप्टर 4 चतुर्थोऽध्यायः फ्रॉम श्लोका नंबर 23 until श्लोका नंबर 42. That is the end of chapter 4. This is also referred as Shakradaya Stuti or Devi Stuti. शूलेन पाहि नो देवी शूलेन पाहि नो देवी शूलेन पाहि नो देवी शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके पाहि खड्गेन चाम्बिके पाहि खड्गेन चाम्बिके पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि घण्टास्वनेन नः पाहि घण्टास्वनेन नः पाहि घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च चापज्यानिः स्वनेन च चापज्यानिः स्वनेन च चापज्यानिः स्वनेन च प्राच्यां रक्ष प्रतीच्यां च प्राच्यां रक्ष प्रतीच्यां च प्राच्यां रक्ष प्रतीच्यां च प्राच्यां रक्ष प्रतीच्यां च you have to hold the प्राच्यां रक्ष प्रतीच्यां च प्राच्यां रक्ष प्रतीच्यां च प्राच्यां रक्ष प्रतीच्यां च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे चण्डिके रक्ष दक्षिणे चण्डिके रक्ष दक्षिणे चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य sorry गुरुजी ब्राह्मणेनात्मशूलस्य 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 उत्तरस्यां ततेश्वरि उत्तरस्यां तथेश्वरि उत्तरस्यां तथेश्वरि उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि सौम्यानि यानि रूपाणि सौम्यानि यानि रूपाणि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते त्रैलोक्ये विचरन्ति ते त्रैलोक्ये विचरन्ति ते त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि यानि चात्यन्तघोराणि यानि चात्यन्तघोराणि यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् तैरक्षास्मांस्तथा भुवम् तैरक्षास्मांस्तथा भुवम् तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि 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 यानि चास्त्राणि तेऽम्बिके यानि चास्त्राणि तेऽम्बिके यानि चास्त्राणि तेऽम्बिके यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि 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 तैरस्मान् रक्ष सर्वतः तैरस्मान् रक्ष सर्वतः तैरस्मान् रक्ष सर्वतः तैरस्मान् रक्ष सर्वतः ऋषिरुवाच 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 एवं स्तुतासुरैर्दिव्यैः एवं स्तुतासुरैर्दिव्यैः एवं स्तुतासुरैर्दिव्यैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः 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 कुसुमैर्नन्दनोद्भवैः
अर्चिता जगतां दात्री अर्चिता जगतां धात्री अर्चिता जगतां धात्री अर्चिता जगतां धात्री तथा गन्धानुलेपनैः तथा गन्धानुलेपनैः तथा गन्धानुलेपनैः तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर् भक्त्या समस्तैस्त्रिदशैर्भक्त्या समस्तैस्त्रिदशैर्भक्त्या समस्तैस्त्रिदशैर् दिव्यैर्धूपैः सुधूपिता दिव्यैर्धूपैः सुधूपिता दिव्यैर्धूपैः सुधूपिता दिव्यैर्धूपैः सुधूपिता प्राह प्रसादसुमुखी प्राह प्रसादसुमुखी प्राह प्रसादसुमुखी प्राह प्रसादसुमुखी प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् समस्तान् प्रणतान् सुरान् समस्तान् प्रणतान् सुरान् समस्तान् प्रणतान् सुरान् Whenever a halant is there, it should be pronounced as Surane, like that. समस्तान् प्रणतान् सुरान् करेक्ट गुरुजी Correct. समस्तान् प्रणतान् सुरान् समस्तान् प्रणतान् सुरान् देव्युवाच Guruji, one doubt. Is it that Alan? Is it coming in between also? We No, should no. It's only in the end. end. Samastan pranatan suran. Is that correct, Guruji? Correct. Ah. देव्युवाच Devyuvacha, Devyuvacha, Devyuvacha. व्रियतां त्रिदशाः सर्वे Vriyatam tridashas sarve, Vriyatam tridashas sarve, Vriyatam tridashas sarve. यदस्मत्तोऽभिवाञ्छितम् यदस्मत्तोऽभिवाञ्छितं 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 देवावूचुः देवाऊचुः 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 भगवत्या कृतं सर्वम् भगवत्या कृतं सर्वं भगवत्या कृतं सर्वं भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते न किञ्चिदवशिष्यते न किञ्चिदवशिष्यते न किञ्चिदवशिष्यते यदयं निहतः शत्रुर् यदयं निहतः शत्रुर् यदयं निहतः शत्रुर् यदयं निहतः शत्रुर् अस्माकं महिषासुरः अस्माकं महिषासुरः अस्माकं महिषासुरः अस्माकं महिषासुरः यदि चापि वरोदेयस् यदि चापि वरोदेयस् यदि चापि वरोदेयस् यदि चापि वरोदेयस् त्वयास्माकं महेश्वरी त्वयास्माकं महेश्वरी त्वयास्माकं महेश्वरी त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वन्नो संस्मृता संस्मृता त्वं नो संस्मृता संस्मृता त्वं नो संस्मृता संस्मृता त्वं नो हिंसेताः परमापदः हिंसेथाः परमापदः हिंसेताः परमापदः हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिः यश्च मर्त्यस्तवैरेभिः यश्च मर्त्यस्तवैरेभिः यश्च मर्त्यस्तवैरेभिः
त्वां स्तोष्यत्यमलानने त्वां स्तोष्यत्यमलानने त्वां स्तोष्यत्यमलानने त्वां स्तोष्यत्यमलानने तस्य वित्तद्भिविभवैर् तस्य वित्तर्धिविभवैर् तस्य वित्तर्धिविभवैर् तस्य वित्तर्धिविभवैर् तस्य वित्तर्दिविभवैर् तस्य वित्तर्धिविभवैर् तस्य वित्तर्धिविभवैर् तस्य वित्तर्धिविभवैर् धनधारादिसम्पदाम् धनदारादिसम्पदां धनदारादिसम्पदां धनदारादिसम्पदाम् वृद्धये स्मत्प्रसन्ना त्वम् वृद्धये स्मत्प्रसन्नात्वं वृद्धये स्मत्प्रसन्नात्वं वृद्धये स्मत्प्रसन्नात्वं भवेताः सर्वदाम्बिके भवेथा सर्वदाम्बिके भवेता सर्वदाम्बिके भवेथा सर्वदाम्बिके ऋषिरुवाच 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 इति प्रसादिता देवैर् इति प्रसादिता देवैर् इति प्रसादिता देवैर् इति प्रसादिता देवैर् जगतोऽर्ते ततात्मनः जगतोऽर्थे तथात्मनः जगतोऽर्थे तथात्मनः जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली तथेत्युक्त्वा भद्रकाली तथेत्युक्त्वा भद्रकाली तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप बभूवान्तर्हिता नृप बभूवान्तर्हिता नृप बभूवान्तर्हिता नृप इत्येतत्कथितं भूप इत्येतत्कथितं भूप इत्येतत्कथितं भूप इत्येतत्कथितं भूप सम्भूता सा यथा पुरा सम्भूता सा यथा पुरा सम्भूता सा यथा पुरा सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो देवी देवशरीरेभ्यो देवी देवशरीरेभ्यो देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी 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 पुनश्च गौरी देहात् सा पुनश्च गौरी देहात् सा पुनश्च गौरी देहात् सा पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् समुद्भूता यथा भवत् समुद्भूता यथा भवत् समुद्भूता यथा भवत् वदाय दुष्टदैत्यानां वधाय दुष्टदैत्यानां वधाय दुष्टदैत्यानां वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः तथा शुम्भनिशुम्भयोः तथा शुम्भनिशुम्भयोः तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां रक्षणाय च लोकानां रक्षणाय च लोकानां रक्षणाय च लोकानां देवानाम् उपकारिणी देवानामुपकारिणी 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 तच्छृणुष्व मया ख्यातम् तच्छृणुष्व मया ख्यातं तच्छृणुष्व मया ख्यातं तच्छृणुष्व मया ख्यातं यथा वत्कथयामि ते ह्रीं वोम् यथावत् कथयामि ते ह्रीं ॐ यथावत् कथयामि ते ह्रीं ॐ
यथावत् कथयामि ते। ह्रीं ॐ। ॐ श्री जगदम्बार्पणमस्तु। ॐ श्री जगदम्बार्पणमस्तु। ॐ श्री गुरुभ्यो नमः। थैंक यू गुरुजी। Thank you so much.